अथ श्री गोपाल सहस्रनाम स्तोत्रम् विनियोगः। ओम अस्य श्री गोपाल सहस्रनाम स्तोत्र मंत्रस्य श्री नारद ऋषिः अनुष्टुप् छन्दः। श्री गोपालो देवता कामो बीजं मायाशक्तिः चंद्रः कीलकम् श्रीकृष्णचंद्र भक्ति रूप फल प्राप्तये श्री गोपाल सहस्रनाम जपे पाठे च विनियोगः। ओम ऐं क्लीं बीजम् ओम श्रीं ह्रीं शक्तिः श्री वृंदावन निवासः कीलकम् श्री राधा प्रियं परं ब्रह्मेति मंत्रः धर्मादि चतुर्विध पुरुषार्थ सिद्ध्यर्थे जपे पाठे च विनियोगः। ओम क्लां अंगुष्ठाभ्यां नमः। ओम क्लीं तर्जनीभ्यां नमः। ओम क्लूं मध्यमाभ्यां नमः। ओम क्लैं अनामिकाभ्यां नमः। ओम क्लौं कनिष्ठिकाभ्यां नमः। ओम क्लः करतलकरपृष्ठाभ्यां नमः। ओम क्लां हृदयाय नमः। ओम क्लीं शिरसे स्वाहा। ओम क्लूं शिखायै वसट्। ओम क्लैं कवचाय हुं। ओम क्लौं नेत्रत्रयाय वौसट्। ओम क्लः अस्त्राय फट्। अथ ध्यानम्। कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावली गोपस्त्री परिवेष्टितो विजयते गोपालचूडामणिः फुल्लेन्दीवरकान्तिमिन्दुवदनं वरहावतं सप्रियं श्रीवत्साङ्कमुदारकौस्तुभधरं पीताम्बरं लङ्कृतं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्घावृतं गोविन्दं कलवेणुवादनपरं दिव्यांगभूषं भजे। अत श्री गोपाल सहस्रनाम स्तोत्र प्रारंभः। ओम क्लीं देवः कामदेवः कामबीजशिरोमणिः श्री गोपालो महीपालः सर्ववेदांगपारगः धरणीपालको धन्यः पुण्डरीकः सनातनः गोपतिर्भूपतिः शास्ता प्रहर्ता विश्वतोमुखः आदिकर्ता महाकर्ता महाकालः प्रतापवान् जगज्जीवो जगद्धाता जगद्भर्ता जगद्वसुः मत्स्यो भीमः कुः भर्ता हर्ता वाराहमूर्तिमान् नारायणो ऋषिकेशो गोविन्दो गरुडध्वजः गोकुलेन्द्रो महाचन्द्रः सर्वरी प्रियकारकः कमलामुकलोलाक्षः पुण्डरीकसुभावः दुर्वासाः कपिलो भौमः सिन्धुसागरसङ्गमः गोविन्दो गोपतिर्गोत्राकालिन्दी प्रेमपूरकः गोपस्वामी गोकुलेन्द्रो गोवर्धनवरप्रदः नन्दादिगोकुलत्राता दाता दारिद्र्यभञ्जनः सर्वमङ्गलदाता च सर्वकामप्रदायकः आदिकर्ता महीभर्ता सर्वसागरसिन्धुजः गजगामी गजोद्धारी कामी कामकलानिधि कलङ्करहितश्चन्द्रो बिम्बास्यो बिम्बसत्तमः मालाकारः कृपाकारः कोकिलास्वरभूषणः रामो नीलाम्बरो देवो हलिदुर्दममर्दनः सहस्राक्षपुरीभेत्ता महामारी विनाशनः शिवः शिवतमो भेत्ता बलारातिप्रपूजकः कुमारी वरदायी च वरेण्यो मीनकेतनः नरो नारायणो धीरो राधापतिरुदारधीः श्रीपतिः श्रीनिधिः श्रीमान् मापतिः प्रतिराजः वृन्दापतिः कुलग्रामी धामी ब्रह्म सनातनः रेवती रमणो रामश्चञ्चलश्चारुलोचनः रामायणशरीरोऽयं स रामी रामश्रियः पतिः सर्वरः सर्वरी शर्वः सर्वत्र शुभदायकः राधा राधयितो राधी राधा चित्तप्रमोदकः
राधारति सुखोपेतो राधा मोहन तत्परः राधावशीकरो राधा हृदयाम्भोज षट्पदः राधालिङ्गन सम्मोहो राधा नर्तन कौतुकः राधा संजात संप्रीति राधा कामफलप्रदः वृन्दापतिः कोशनिधिः कोकशोकविनाशकः चन्द्रापतिश्चन्द्रपतिश्चण्डको दण्डभञ्जनः रामो दासरथी रामो भृगुवंशसमुद्भवः आत्मा रामोजितक्रोधो मोहो मोहान्धभञ्जनः वृषभानुर्भवो भावः काश्यपिः करुणानिधिः कोलाहलो हलीहलधरप्रियः राधामुखाब्जमार्तण्डो भास्करो रविजो विदुः विधिर्विधाता वरुणो वारुणी प्रियः रोहिणी हृदयानन्दी वसुदेवात्मजो बली नीलाम्बरो रौहिणेयो जरासन्धवधोमलः नागो नवाम्भो विरुदो वीरः वरदो बली गोपतो विजयी विद्वांसि विविष्टः सनातनः परशुरामवचोग्राही वरग्राही सृगालः तमघोषोपदेष्टा च रथग्राही सुदर्शनः वीरपत्नीयशस्त्राता जराव्याधिविघातकः द्वारकावास तत्त्वज्ञो हुतासनवरप्रदः यमुनावेगसंहारी नीलाम्बरधरः प्रभुः विभुसरासनो धन्वी गणेशो न गणनायकः लक्ष्मणो लक्ष्यो रक्षो वंशविनाशनः वामनो वामनीभूतो वमनो वामनारुहः यशोदानन्दनः कर्ता यमलार्जुनमुक्तिदः उलूखली महामानी दामबद्धः वै समी भक्तानुकारी भगवान् केशवोच्चलधारकः केशिहा मधुहा मोही वृषासुरविघातकः अघासुरविनाशी च पूतना मोक्षदायकः कुब्जा विनोदी भगवान् कंसमृत्युर्महामखी अश्वमेधो वाजपेयो गोमेधो नरमेधवान् कन्दर्पकोटिलावण्यश्चन्द्रकोटिसुशीतलः रविकोटिप्रतीकाशो वायुकोटिमहाबलः ब्रह्मा ब्रह्माण्डकर्ता च कमला वाञ्छितप्रदः कमलाक्षश्च कमलामुखलोलुपः कमलाव्रतधारी च कमलाभः पुरन्दरः सौभाग्याधिकचित्तोऽयं महामायी महोत्कटः तारकारी सुरत्राता मारीचक्षोभकारकः विश्वामित्रप्रियो दान्तो रामो राजीवलोचनः लङ्काधिपकुलध्वंसी विभीषणवरप्रदः सीतानन्दकरो रामो वीरो वारिनिबन्धनः खरदूषणसंहारी साकेतपुरवासनः चन्द्रावलीपतिः कूलः केशीकंसवधोमरः माधवो मधुहा माध्वीको माधवो मधुः मुञ्जाटवीगाहमनो धेनुकारिर्धरात्मजः वंशीवटविहारी च गोवर्धनवनाश्रयः तथा तालवनोद्देशी भाण्डीरवनशङ्खः तृणावर्तकथाकारी वृषभानुसुतापतिः राधाप्राणसमो राधा वदनाब्जमधुव्रतः गोपीरञ्जनदैवज्ञो लीलाकमलपूजितः क्रीडाकमलसन्दोहो गोपिकाप्रीतिरञ्जनः रञ्जको रञ्जनो रङ्गो रङ्गी रङ्गमहीरुहा कामः कामारिभक्तोऽयं पुराणपुरुषः कविः नारदो देवलो भीमो बालो बालमुखाम्बुजः अम्बुजो ब्रह्मसाक्षी च योगी दत्तवरो मुनिः वृषभा पर्वतो ग्रामो नदीपवनवल्लभः पद्मनाभः सुरज्येष्ठो ब्रह्मा रुद्रो महीभूषितः गणानां त्राणकर्ता च गणेशो ग्रहीलोग्रही गणाश्रयो गणाध्यक्षः क्रोडीकृतजगत्त्रयः यादवेन्द्रो द्वारकेन्द्रो मधुरा वल्लभो धुरी भ्रमरः कुन्तली कुन्ती सुतरक्षी महामखी यमुना वरदाता च काश्यपस्य वरप्रदः शङ्खचूडवधोद्दामो गोपीरक्षणतत्परः पाञ्चजन्यकरो रामी त्रिरामी वनजो जयः फाल्गुनसखो विराधवधकारकः रुक्मिणी प्राणनाथश्च सत्यभामा प्रियङ्करः कल्पवृक्षो महावृक्षो दानवृक्षो महाफलः अंकुशो भूसरो भामो भामको भ्रामको हरिः सरलः शाश्वतो वीरो यदुवंशी शिवात्मकः प्रद्युम्नो बलकर्ता च प्रहर्ता दैत्यः प्रभुः महाधनो महावीरो वनमाला विभूषणः तुलसीदाम शोभाढ्यो जालन्धर विनाशनः
सूरः सूर्यो मृकण्डश्च भास्करो विश्वपूजितः रविस्तमोहा बह्निश्च बाडवो बडवानलः दैत्यदर्पविनाशी च गरुडो गरुडाग्रजः गोपीनाथो महीनाथो वृन्दानाथो वरोधकः प्रपञ्ची पञ्चरूपश्च लताकुल्मश्च गोपतिः गङ्गा च यमुना रूपो गोदा वेत्रवती तथा कावेरी नर्मदा तापी गण्डकी सरयूस्तथा राजसस्तामसः सत्त्वी सर्वाङ्गी सर्वलोचनः सुधामयो मृतमयो योगिनी वल्लभः शिवः बुद्धो बुद्धिमतां श्रेष्ठो विष्णुर्जिष्णुः सचीपतिः वंशी वंशधरो लोको विलोको मोहनासनः रवरावो रभो रावो बालो बालबलाहकः शिवो रुद्रो नलो नीलो लाङ्गलीलाङ्गलाश्रयः पारदः पावनो हंसो हंसारूढो जगत्पतिः मोहिनी मोहनो मायी महामायो महामखी वृषो वृषाकपिः कालः काली दमनकारकः कुब्जा भाग्यप्रदो वीरो राजरजकक्षयकारकः कोमलो वारुणो राजा जलजो जलधारकः हारकः सर्वपापघ्नः परमेष्टि पितामहः खड्गधारी कृपाकारी राधारमणसुन्दरः द्वादशारण्यसंभोगी शेषनागफणालयः कामश्यामः शुकः श्रीधः श्रीपतिः श्रीनिधिः कृतिः हरिर्हरो नरो नारो नरोत्तमैषु प्रियः गोपाली चित्तहर्ता च कर्ता संसारतारकः आदिदेवो महादेवो गौरी गुरुरनाश्रयः साधुर्मधुर्विधुर्धाता भ्राता क्रूरपरायणः रोलम्बी च हयग्रीवो वानरारिर्वनाश्रयः वनं वनीवनाध्यक्षो महावन्द्यो महामुनिः स्यमन्तकमणिप्राज्ञो विज्ञो विघ्नविघातकः गोवर्धनो वर्धनीयो वर्धनी वर्धनप्रियः वर्धन्यो वर्धनो वर्धी वार्धिन्यः सुमुखप्रियः वर्धितो वृद्धको वृद्धो वृन्दारकजनप्रियः गोपालरमणी भरता शाम्बकुष्ठविनाशनः रुक्मिणीहरणः प्रेम प्रेमी चन्द्रावलीपतिः श्रीकर्ता विश्वभर्ता च नरो नारायणो बली गणो गणपतिश्चैव दत्तात्रेयो महामुनिः व्यासो नारायणो दिव्यो भव्यो भावुकधारकः स्वश्रेयसं शिवं भद्रं भावुकं भविकं शुभं शुभात्मकः शुभशास्ता प्रशास्ता मेघनादः ब्रह्मण्यदेवो दीनानामुद्धारकरक्षणक्षमः कृष्णः कमलपत्राक्ष कृष्णः कमललोचनः कृष्णः कामी सदा कृष्णः समस्तप्रियकारकः नन्दो नन्दी महानन्दी मादी मादनकः किली मिली हिली गिली गोली गोलो गोलालयो गुली गुग्गुली मार्गी साकी वटः पिप्पलकः कृति म्लेच्छः कालकरत्कालहर्ता च यशोदा यस एव च अच्युतः केशवो विष्णुर्हरिः सत्यो जनार्दनः हंसो नारायणो लीलो नीलो भक्तिपरायणः जानकी वल्लभो रामो विरामो विघ्ननाशनः सहस्रांशुर्महाभानुर्वीरबाहुर्महोदधिः समुद्रोब्धिरकूपारः पारावारः सरित्पतिः गोकुलानन्दकारी च प्रतिज्ञापरिपालकः सदा रामः कृपारामो महारामो धनुर्धरः पर्वतः पर्वताकारो गयो गेयो द्विजप्रियः कम्बलास्वतरो रामो रामायणप्रवर्तकः द्यौर्दिवो दिवसो दिव्यो भव्यो भाविभयापः पार्वती भाग्यशयितो भ्राता लक्ष्मी विलासवान् विलासी साहसी सर्वी गर्वी गर्वतलोचनः मुरारिर्लोकधर्मज्ञो जीवनो जीवनान्तकः यमो यमादिर्यमनो यामी यामविधायकः वंशुलेपांशुलेपांशुः पाण्डुरर्जुनवल्लभः ललिता चन्द्रिका माली माली मालाम्बुजाश्रयः अम्बुजाक्षो महायक्षो दक्षश्चिन्तामणिः प्रभुः मणिर्दिनमणिश्चैव केदारोपदराश्रयः वदरीवनसम्प्रीतो व्यासः सत्यवतीसुतः अमरारिनिहन्ता च सुधा सिन्धुर्विधूदयः चन्द्रो रविशिवः शूली चक्री चैव गदाधरः श्रीकर्ता श्रीपतिः श्रीधः श्रीदेवो देवकीसुतः श्रीपतिः पुण्डरीकाक्ष पद्मनाभो जगत्पतिः वासुदेवो प्रमेयात्मा केशवो गरुडध्वजः नारायणः परन्धाम देवदेवो महेश्वरः चक्रपाणिः कलापूर्णो वेदवेद्यो दयानिधिः
भगवान् सर्वभूतेषु गोपालः सर्वपालकः अनन्तो निर्गुणोऽनन्तो निर्विकल्पो निरञ्जनः निराधारो निराकारो निराभासो निराश्रयः पुरुषः प्रणवातीतो मुकुन्दः परमेश्वरः क्षणावनिः सार्वभौमो वैकुण्ठो भक्तवत्सलः विष्णुर्दामोदरः कृष्णो माधवो मधुरापतिः देवकी गर्भसम्भूतो यशोदावत्सलो हरिः शिवः शङ्करशनः शम्भुर्भूतनाथो दिवस्पतिः अव्ययः धर्मः सर्वधर्मज्ञो निर्मलो निरुपद्रवः निर्वाणनायको नित्यो नीलजीमूतसन्निभः कलाक्षयश्च सर्वज्ञः कमलारूपतत्परः ऋषिकेशः स्फीतवासो वसुदेवप्रियात्मजः नन्दगोपकुमारार्यो नवनीतासनः प्रभुः पुराणपुरुषश्रेष्ठः शङ्खपाणिः सुविक्रमः अनिरुद्धश्चक्ररथः सार्ङ्गपाणिश्चतुर्भुजः गदाधरः गोविन्दो नन्दकायुधः वृन्दावनचरः सौरिर्वेणुवाद्यविशारदः तृणावर्तान्तको भीमो साहसो बहुविक्रमः सकटासुरसंहारी बकासुरविनाशनः धेनुकासुरसङ्घातः पूतनारिन्द्रकेसरी पितामहो गुरुः साक्षी प्रत्यगात्मा सदाशिवः अप्रमेयः प्रभुप्राज्ञो प्रतर्क्यः स्वप्नवर्धनः धन्यो मान्यो भवो भावो धीरः शान्तो जगद्गुरुः अन्तर्यामीश्वरो दिव्यो दैवज्ञो देवता गुरुः श्रीराब्धिशयनो धाता लक्ष्मीमान् लक्ष्मणाग्रजः धात्रीपतिरमेयात्मा चन्द्रशेखरपूजितः लोकसाक्षी जगच्चक्षु पुण्यचारित्रकीर्तनः कोटिमन्मथसौन्दर्यो जगन्मोहनविग्रहः मन्दस्मिततमो गोपो गोपिका परिवेष्टितः पुल्लारविन्दनयनश्चाणूरान्ध्रनिषूधनः इन्दीवरदलश्यामो बर्हिबर्हावतंसकः मुरलीनिनदाह्लादो दिव्यमाल्याम्बराश्रयः सुकपोलयुगः शुभ्रूयुगलः सुललाटकः कम्बुग्रीवो विशालाक्षो लक्ष्मीवान् शुभलक्षणः पीनवक्षाश्चतुर्बाहुश्चतुर्मूर्तिस्त्रिविक्रमः कलङ्करहितः शुद्धो दुष्टशत्रुनिबर्हणः किरीटकुण्डलधरस्कटकाङ्गदमण्डितः मुद्रिकाभरणोपेतः कटिसूत्रविराजितः मञ्जीररञ्जितपदः सर्वाभरणभूषितः विन्यस्तपादयुगलो दिव्यमङ्गलविग्रहः गोपिकानयनानन्दः पूर्णचन्द्रनिभाननः समस्तजगदानन्दः सुन्दरो गुलोकनन्दनः यमुनातीरसञ्चारी राधा मन्मथवैभवः गोपनारी प्रियो दान्तो गोपीवस्त्रापहारकः शृङ्गारमूर्तिश्रीधामातारको मूलकारणं सृष्टिसंरक्षणोपायः क्रूरासुरविभञ्जनः नरकासुरहारी च मुरारिर्वैरिमर्दनः आदितेयप्रियो दैत्यभीकरश्चेन्दुशेखरः जरासन्धकुलध्वंसी कंसारातिसुविक्रमः पुण्यश्लोकः कीर्तनीयो यादवेन्द्रो जगन्नुतः रुक्मिणीरमणः सत्यभामा जाम्बवती प्रियः मित्रविन्दानाग्रजिति लक्ष्मणा समुपासितः सुधाकरकुले जातोऽनन्तप्रबलविक्रमः सर्वसौभाग्यसम्पन्नो द्वारकायामुपस्थितः भद्रासूर्यसुतानाथो लीलामानुषविग्रहः सहस्रषोडशस्त्रीशो भोगमोक्षैकदायकः वेदान्तवेद्यसंवेद्यो वैद्यब्रह्माण्डनायकः गोवर्धनधरो नाथः सर्वजीवदयापरः मूर्तिमान् सर्वभूतात्मार्तत्राणपरायणः सर्वज्ञः सर्वसुलभः सर्वशास्त्रविशारदः षड्गुणैश्वर्यसम्पन्नः पूर्णकामो धुरन्धरः महानुभावः कैवल्यदायको लोकनायकः आदिमध्यान्तरहितः शुद्धसात्विकविग्रहः असमानः समस्तात्मा शरणागतवत्सलः उत्पत्तिस्थितिसंहारकारणं सर्वकारणं गम्भीरः सर्वभावज्ञः सच्चिदानन्दविग्रहः विश्वक्सेनः सत्यसन्धः सत्यसान् सत्यविक्रमः सत्यव्रतः सत्यसंज्ञः सर्वधर्मपरायणः आपन्नार्तिप्रशमनो द्रौपदीमानरक्षकः गन्धर्पजनकः प्राज्ञो जगन्नाटकवैभवः भक्तिवश्यो गुणातीतः सर्वैश्वर्यप्रदायकः दमघोषसुतद्वेषी बाणबाहुविखण्डनः
भीष्मभक्तिप्रदो दिव्या कौरवान् वयनासनः कौन्तेयप्रियबन्धुश्च पार्थस्यन्दनसारथिः नारसिंहो महावीरस्तम्भजातो महाबलः प्रह्लादवरदः सत्यो देवपूज्यो भयङ्करः उपेन्द्र इन्द्रावरजो वामनो बलिबन्धनः गजेन्द्रवरदस्वामी सर्वदेव नमस्कृतः शेषपर्यङ्कशयनो वैनतेयरथोजयी अव्याहतबलैश्वर्यसम्पन्नः पूर्णमानसः योगेश्वरेश्वरः साक्षी क्षेत्रज्ञो ज्ञानदायकः योगी हृत्पङ्कजावासो योगमाया समन्वितः नादबिन्दुकलातीतश्चतुर्वर्गफलप्रदः सुषुम्ना मार्गसञ्चारी देहस्यान्तरसंस्थितः देहेन्द्रियमनः प्राणसाक्षी चेतः प्रसादकः सूक्ष्मः सर्वगतो देही ज्ञानदर्पणगोचरः तत्त्वत्रयात्मको व्यक्तः कुण्डलीशमुपाश्रितः ब्रह्मण्यः सर्वधर्मज्ञः शान्तो दान्तो गतक्लमः श्रीनिवासः सदानन्दो विश्वमूर्तिर्महाप्रभुः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् समस्तभुवनाधारः समस्तप्राणरक्षकः समस्तसर्वभावज्ञो गोपिका प्राणवल्लभः नित्योत्सवो नित्यसौख्ये नित्यश्रीर्नित्यमङ्गलः व्यूहार्चितो जगन्नाथः श्रीवैकुण्ठपुराधिपः पूर्णानन्दघनीभूतो गोपवेशधरो हरिः कलापकुसुमश्यामः कोमलः शान्तविग्रहः गोपाङ्गनावृतोऽनन्तो वृन्दावनसमाश्रयः वेणुवादरतश्रेष्ठो देवानां हितकारकः बालक्रीडासमासक्तो नवनीतस्य तस्करः गोपालकामिनी जारश्चोरजारशिखामणिः परज्योतिः पराकाशः पराभासः परिस्फुटः अष्टादशाक्षरो मन्त्रो व्यापको लोकपावनः सप्तकोटिमहामन्त्रशेखरो देवशेखरः विज्ञानज्ञानसन्धानस्तेजो राशिर्जगत्पतिः भक्तलोकप्रसन्नात्मा भक्ता भक्तमन्दारविग्रहः भक्तदारिद्र्यदमनो भक्तानां प्रीतिदायकः भक्ताधीनमनाः पूज्यो भक्तलोकविशिवङ्करः भक्ताभीष्टप्रदः सर्वभक्ताघौघनिकृन्तनः अपार करुणासिन्धुर्भगवान् भक्ततत्परः अपार करुणासिन्धुर्भगवान् भक्ततत्परः इति श्रीसम्मोहनतन्त्रे पार्वतीश्वरसंवादे श्रीगोपालसहस्रनामस्तोत्रं सम्पूर्णम्।